ततः पुराणो यतो देवा बुधजायन्त विश्वे ततश्चिदाजनिभीष्टप्रवृद्धो मातरममुयावत्तवेगः नामतो निराया दुर्गैतत्तीरश्चनाः पाश्वान्निर्गमाणि भूमि मे अग्रदाकत्वा नियुध्यैत्वेन सन्त्वेन वृच्छै राजतीं मातरमन्वचष्टननानुगान्यनुगमानि अष्टगृहे अभिवत्सो ममिन्द्रस्तदधन्यम् शम्भोः सुतस्य इन्द्रधकृणभद्यम् सहस्रम् मासो जभार शरदश्च पूर्वीः नहीन्वस्य प्रतिमानमस्य जातेषु कले जनित्वाः अवद्यमेव मन्यमाना गुहाकरिन्द्रम् माता वीर्येणान्वेष्टम् अधोदस्तात् सुजमत्कम् वसानारोदसी अपृणाज्जायमानः एता अर्षम् चललाभवन्ति यर्दावधीरिव सङ्क्रोशमानाः एता विवृच्छविदम्भनन्ति कमापो अद्रिम् परिधिम् लूजन्ति विमृष्मितस्मै लिपिता भनन्ते कस्यापद्यन्ति दिशन्तापाः मैतान् पुत्रो महतावधेन वृत्कम् जघन्वा सृजद्विसिन्धून् ममच्छनत्वायुपतिः परा सममच्छनत्वा कुशवा जगार ममच्चिदापश्युषमे ममर्घ्यर्ममच्चितिङ्गः सहसोदधिष्ठत् ममच्चलते मघपञ्चम् सोनिविद्वा अपहनो जघान उत्तरो बभूवाञ्छिरो दासस्य संवीणग्बधेन दृष्टिः स सुभश्च वीरम् तभागमनाधृष्टम् ऋषभम् तुम् रवीन्द्रम् अनीलम् वत्सम् जरथाय माता स्वयम् गातुम् तन्वयिच्छमानम् उतमाता महिषमङ्गवेन दधीत्वा जगति पुत्रदेवाः अथा ब्रवीद्वृत्रमिन्द्रो हनिष्यम् सहे विष्णोवितरम् विक्रमस्व कस्ते मातरम् विधवामदग्रच्छृङ्गस्वामजिघाम् सत्करम् तम् कस्ते देवो अधीमाद्यीगासीत्यत्राक्षीणा इतरम् पादगृह्य अमर्त्यासु न आन्त्राणि पेचेन देवेषु विविधे वर्धितारम् अपश्यम् जायामनहीयमानामधामे श्येनो मध्वाजभार एव भद्रम् नो अपि वातयमनाः हरिः एवात्मामिन्द्रवज्रन्नत्र विश्वे देवासः सुभवासभूमाः मामुहेरोदसी वृद्धमृष्टम् विवेकमिद्रेणते वृत्रहत्ये सृजन्त जिव्रयो न देवा भुवः सम्रालिम्
सत्ययोनिः अहन्नहिम् परिसजानवन्न प्रवर्तनीररदो विश्वधेनाः अदृक्नवन्तम् विजतमबुद्ध्यमानम् सुषुपानमिन्द्र सप्त प्रतिप्रपत आसजानमहिम् वज्रेण विरीना अपर्वन् अक्षोदयच्छव साक्षामबुद्धम् वार्णवतस्तवीषेभिरिन्द्राः ग्राण्यौ ज्ञातुसमानवोजो वाभिनत्ककुभः पर्वतानाम् अभिप्रदर्दर्जनयो न गर्भम् रसाजिव प्रजायुः साकमद्रयः अदर्पयो विसृतमुब्जभूर्णेन्द्रम् वृताम् हरिणा इन्द्रसिन्धून् त्वम् महीमवनिम् विश्वधेनाम् दुर्गीताये वैयायक्षरन्ति अरमयो नमसे जगन्नस्मृतरणाम् अगृणोदिन्द्रसिन्धून् वाग्रुवो न भन्वो ओ न वक्वाद्भस्राः बिन्वद्युपदेर्वृदज्ञाः मन्वाङ्यद्राङ्गमृणकृषाणाम् अधोगिन्द्रस्तर्यो ओदम् सुपत्नीः पूर्वे ऋषभः सरदस्त्रगोत्तावृत्रम् जघन्वासृजद्विसिन्धून् परिष्ठिता अतृणद्वद्बधानाः श्रीराजिन्द्रस्रवीतवे पृथिव्या अम्रेभिः पुत्रमग्रुवो अधानम् निवेशनाद्धरिभाजभर्ता या अन्धो अख्यदहीमादधानो निर्भोजुखच्चित्समरम् तपर्व तदे पूर्वाणि करणानि विप्रा विद्वान् आह विदुषे करांसि यथा यथा वृष्ण्याः निःस्वगोत्तापांसि राजन्नर्या विवेशीः नोष्टुदयम् तनुग्रे नानयिषम् चरित्रेण द्यो ओलवीवेः कालिजे हरिवो ब्रह्मणव्यम् धियास्याः मरथ्यस्वदासाः आन इन्द्रो दूरादान आसादभिष्टिकृतमसेयासदुग्रः भोजिष्ठेभिर्नृपतिर्वज्रबाहुः सङ्गे समत्सु दुर्मणिः प्रतन्यून् आन इन्द्रो हरिभिर्यात्मत्सार्वासीनो वसे राधसे च इष्टादिवज्रीमघवाभिरप्सीमम् यज्ञमनूनो वाजसातौ इमम् यज्ञम् त्वमस्माकमिन्द्रपुरोदधत्सनिष्यसि कृतम् नः स्वग्नेव वज्रेन् सनयेधनानाम् त्वया वयमर्य आयुञ्जयेम वृषन्नः सुमनावुपाके सोमस्य न सुषूतस्य स्वभावः वायुन्द्रप्रतिभृतस्य मध्वस्य मन्दसाममदः पृष्ट्येन योरक्तऋषिभिर्नवेभिर्वृक्षो न भक्पशृण्यो न येताः पर्यो न योषामभिमन्यमानोच्छाः विवग्निपुरुहोतमिन्द्रम्
हिरण्ययस्तुतावान्द्रः सना देवसहसे जातपुत्रः आदर्दावज्रम् सवीरम् न भीमपुत्रे वकोसम् वसूनाम् दृष्टम् यस्य वर्ता जनुषान्वस्ति न राधसामरीतामघस्य वारुढानस्तविषेवपुत्रास्मभ्यम् दद्धि पुरुहूतराजः ईक्षे राजः क्षयस्य दर्शनीनामुदभ्रजनामवर्तासिगोनाम् शिक्षानरस्य मिथेषु प्रभावान् वस्वो राशिमभिनेतासि भूमिम् यादच्छृण्वे सच्चासचष्टो यजाः गृणोति मुहुकाति दृष्वः वृदासुषे विचयिष्टो अम्भोधाः दधाति द्रवीणम् चरित्रे मानो मर्धीराभरदद्धितन्नः प्रदासुषे दातवे भूरि यत्ते भव्ये देष्णे स्वस्ते अस्मिन्तमुखे प्रब्रवामभयमिन्द्रस्तुवन्तः नोष्टुतयिन्द्रनो गृणानयिषम् चरित्रे नद्यो ओनपीपेः कारिते हरिवो ब्रह्मणव्यम् धियास्याः मरत्यः सदासाः आयात्मिन्द्रो वसमुपनयिहस्तुतस्य धमादस्तु सूराः आवृधानस्तवीशीर्यस्य पूर्वेर्यो नक्षत्रमभिभूतिपुष्यात् तस्य दिहस्तवधवृष्ण्यानि विद्युम्नस्य विराधसोनृन् यस्य क्रतुर्विदध्यो सात्मान्तरुद्राभ्यस्ति कृष्टिः आयात्मिन्द्रो दिवा पृथिव्यामक्षु समुद्रादुतभापुरीषात् स्वर्णराधवसेनो मरुत्वान् परापतो वासदानाधृतस्य सूरस्य राजो बृहतो ययीसे तमुष्टवामविदधेष्विन्द्रम् यो वायुना जयति गोमधीषु प्रधृष्णुयानयति वस्यो अच्छ उपयो नमो नमसिस्तभाजन्नियत्तिवाजम् जनयन्निदध्यै यदा नः पूर्वमानबुद्धैरेन्द्रम् कृण्वेद सदनेषु होताः धिषा यदि धिषण्यन्तः शरण्यान् सदमन्तो अद्रिमौसिजस्य गोहे आदुरोषाः पास्त्यस्य होतायो नो महान् संवरणेषु वह्निः तत्रायतीम् बार्भरस्य वृष्टस्य शक्तिदुष्मस्तु पते भराय गुहायतीमौसिजस्य गोहे प्रयद्धिये प्रायसेमदाय यत्तराहंसि पर्वतस्य वृन्देवयोभिर्जिन्वे अपाम् जवांसि यद्गौरस्य गभयस्य गोहे यजीवाजाय शुद्ध्यो वहन्ति भद्राते हस्तासु मृगोदपानि प्रयन्तारास्तु पते राध इन्द्र राधे निषत्तिमुनो मत्सिगिन्नो दुर्हर्षसेदा तवावु
एवावस्व इन्द्रः सत्यः सम्राड्ढन्ता वृत्रम् वरीवः पूरमेकः पुरुष्टुतः क्रत्वा नस्तग्धिराजो भक्षीयते वसोदैव्यस्य नोष्टुत इन्द्रनो गृणानयिषम् जरित्रे नद्यो ओनपीपेः कारिते हरिभो ब्रह्मणव्यम् धियास्याः मरथ्यः सदासाः यन्न इन्द्रो जुजुषे यच्चवष्टितम् नो महान् कारति सुष्म्याचीत् ब्रह्मस्तोमम् मघवासोममुक्तायो अस्मानम् समसा बिभ्रतेति वृषम् धिन्तदूरस्यमस्यन् उग्रो बाहुभ्याम् नृतवत्सजीवान् श्रिये परुष्णे मुषमानपूर्णान्यस्याः पर्वाणि सख्याय विद्ये यो देवो देवतमो जायमानो महो वाजेभिर्महद्भिश्चतुष्मैः उदानो वज्रम् वाक्वोरुसन्तम् ब्राह्मणेन रेजयत्प्रभूम विश्वारोधांसि प्रपतश्च पूर्वेद्यौ दृष्ट्वामन्त्रेजदक्षाः मातराभरति शुष्ण्यागो नृहत्परिज्वन्नोऽनुबन्तवादाः तादूत इन्द्रमहतो महानि विश्वेष्वित्सवनेषु प्रवाच्याः यच्छूरधृष्णो धृषदाद दृष्ट्वा न हिंवज्रेण सुमसा विवेशीः तादूते सत्यातो बिन्वम् न विश्वाप्नधेनवस्य स्नते वृष्णवूध्नाः हत्मद्रेणमनोऽभियाना प्रसिन्धभोजवसा चक्रमन्त अत्राह ते हरिवस्तावु देवीरवोभिरिन्द्रस्तवन्तः स्वसारः यच्छ्रीमनुप्रमजो बद्बधाना दीर्घामनुप्रसीदम् चन्द्रयध्यैः विपीलेऽहम् सर्वमध्यो न सिन्धुरात्मासमीसमानस्य शक्तिः अस्मद्रक्षुसुजानस्य यम्या आसन्नरस्मिन् दुर्योजसङ्गोः अस्मै वर्षिष्ठा गृणिः ज्येष्ठा गृह्णानि सत्रा सहुरे सहांसि अस्मभ्यम् वृत्रा सुवनानिरन्ति जयमधर्वर्षो मत्यस्य अस्माकमित्सुरनहि त्वमिन्द्रास्मभ्यम् चित्राम् उपमाहि वाजानि अस्मभ्यम् विश्वायुषणः पुरम् धीरस्माकम् सुमाघवन् बोधिगोदाः नोष्टुत इन्द्रनो गृणानयिषम् दरिद्रे नद्यो ओनपीपेः कारिते हरिवो ब्रह्मणव्यम् धियास्यामरथ्यः सदासाः तथा महामृधक्कस्य होतर्यज्ञम् जुषाणो अभिसोममूधाः पिबन्नुसानो जुषमानो अन्धो ववक्षविश्वस्सु जते धनाय को अस्य वीरस्य धमागमापसमानम् ससुमदिभिः को अस्य तदस्य चित्रम् चेकिते कदूते भूवच्छ समानस्य यज्ञोः
तथा दृढोति हूयमानमिन्द्रः कथा शृण्वन्नवासामस्य वेद अस्य भूर्वीरुपमादयोः कथेन माहुः पपूरिम् चरित्रे कथा समाधस्तमानो अस्य न साधभिद्रवीणन्ति ध्यानः देवो भुवन्नवेदामृतानाम् नमो जगृभ्वाम् अभियज्जुजोषत् तथागतस्य उरगोऽप्युष्टो देवो मत्तस्य सख्यम् जुजोष तथागतस्य सख्यम् सखिभ्योजे अस्मिन् कामम् सुयुजम् तदस्रे इमादमत्रम् सख्यम् सखिभ्यः तदानुजे भ्रात्रम् रब्रवाम श्रिये सुदृशो वपुरस्य सर्गास्वा अन्नचित्रतामविषागोः जिघाम् सम्भरतामनिन्द्राम् वेदिक्ते विघ्मातुजसे अनीका ऋणादित्यत्र ऋणयान भुग्रो दूरे अज्ञाता उषसो बबाधे यस्य हि सुहृदः सन्ति पूर्वेर्तस्य धीतिर्वृजिनानि हन्ति यस्य श्लोको बधिराजदर्दकर्णा बुधानः सुजमान आयोः तस्य दृढाधरुणानि सन्ति पुरूणि चन्द्रावपूषे वपुंषि दीर्घमेषणन्तवृक्षऋतेन गावऋतमाविवेशुः बालऋतमिद्वरोत्कृतस्तु गजावो गव्योः धृताय पृथ्वी बहुरे गभीरे धृताय धेनुपरमे दुहाते नोष्टुतयम् प्रणो गृहालयिषम् दरिद्रे नद्यो ओनपीपेः अकालिते हरिवो ब्रह्मणव्यम् धियास्यामरथ्यः सदासाः सोनमिन्द्रमरुवाचीनम् राधसाववर्तते नदिर्हि वीरो गृणते वसूनिसगोपनिर्निष्ठिधाम् नो जनासः सवृग्नहत्येहव्यस्तयेभ्यस्तुष्टुदयिन्द्रः सत्यराधाः तयामन्नामघवामत्याय ब्रह्मण्यते सुष्णये परिबोधात् तमिन्नरो विह्वयन्ते समीकेरिक्वाम् सस्तम्भः कृण्वतत्राम् विलोयत्यागमुभयासो अग्मन्नरस्तोकस्य तनयस्य सातौ ूयम् दीक्षितयो योगमुग्रासुषानासो विशो अन्नसातौ संयद्विशो वृत्तन्तयुध्मादिन्नेमयिन्द्रयन्ते अभीके आदिद्धनेम इन्द्रियम् यजन्तादित्पत्तिः पूरोणासम् विरिच्चात् आदित्सोमो विपवृच्छादसुष्वेनादिज्यूजोषवृषभम् यजध्यै राज्ञस्मैव भोजयिच्चेन्द्राय सोमामुसते सुनोति सद्धीनेन मनसा वीवेनन्त्वमित्सखायम् कृणुते समत्सु यइन्द्राय सुनवत्सोममद्यपदात्पत्तिरुतभृज्जातिधानाः
अतीमनायो रुषधा निहर्यन्तस्मिन् दधगृहणं सुष्ममिन्द्राः यदा स मर्यं यचेर्घावादीर्घं यदाजिमभ्यर्च्य दर्यः अधिक्रदृषणं पत्न्यच्छादुरो नानिशीतं स्वमसुद्भिः भूयसामस्तमचरत्कनीयो विक्रीतो अकानिषं पुनर्यन् भूयसाकनीयो नारीरेद्दीना दक्षाविदोहन्ति प्रवाणम् अजिमन्दसभिर्ममेन्द्रम् क्रीणाति धेनुभिः यजाभृत्राणि जङ्घनदधैनं मे पुनर्ददत् नोऽस्तुतयिं रणो गृह्णानयिषं जनित्रेण द्यो नपीपेः जय हरिभो ब्रह्मण्यं विशास्यामरत्यस्वदासाः देवताः बहुसन्निन्द्रस्तसख्यं जुजोष महेपसे पार्याय समिद्धे अग्नौ सुमयीते ओ नामपचसा सोम्याजमनाजुर्मा भवति वस्तगुस्राः ऐन्द्रस्य युज्ञङ्कस्य हितं भ्रात्रं वष्टिकवयेकभूति ओ देवानामो अद्य वृणीते ज्योतिरीट्टे कस्यास्विनामिन्द्रो अग्निसुतस्यां सोऽप्येवन्ति मनसा विवेणम् तस्मा अग्निर्भारतः शर्मयं सद्योक्मस्यात् सूर्यमुच्चरन्तम् इन्द्राय नृपामेत्याहनरेणर्याय नृतमाय नृणा नदञ्जीनन्ति बहवो नभ्रामुर्भस्मा अदितिः शर्मयं सत् ययस्सु प्रियलिङ्गे मनाय प्रियस्तु प्रावी प्रियो अस्य सोमी वीरसुष्मे पत्नीं गृह्णुते केवलेन्द्राः नाजुष्मे राविर्न सखा न जामिर्दुष्प्राव्यो वहन्ते दवातः रेवदा पणिना सख्यमिन्द्रो सुन्वदासु सभाः सङ्गृह्णीते आस्य वेदखिलदिहन्ति नग्नं विदुष्णये भक्तये केवलोऽभूत् इन्द्रं परे वरे मध्यमास इन्द्रं जान्तोपसितास इन्द्रम् इन्द्रं प्रियन्तभूतयुध्यमानानिन्द्रं नरो वाजयन्तो भवन्ते अहं मनोरभवं सूर्यस्ताहं रक्षीवान् गृहीरस्मित्राः अहं वत्समार्जुनेयं वृञ्जेऽहं कविरुषनामस्य धामा अहं भूमिमदधामार्याजाहं वृष्णिं दासुदेवत्याय अहमोहनयं वापसाना मम देवासो हनुकेतमायन् अहं पुरोमन्तसानो वीरं नवसाकं नभतीः संवरस्य शततमं वेश्यं सर्वदा तादिवो दासमतिथिग्मं यदावम्
रसुनविभ्यो मरुतो विरत्वस्येनस्येनेभ्य आसुपत्वाः अधक्रयायस्वधया सुपर्णो हव्यम् भरन्वनवे देवजुष्टम् भरद्यदि विरतो बेबीजानः पथोरुषामनो जवा असर्जि यूयम् ययो मधुना सोम्येनो तस्रवोः विविदेश्येनो अत्र जीवीश्येनो ददमानो अन्तम् परावतस्य गुणो मन्त्रम् मदम् सोमम् भरद्दादृहाणो देवान् दिवो अमुष्णादुत्तरादादाय आदायस्येनो अभरत् सोमम् सहस्रम् सवा अयुतम् च साकम् अत्रापुरम् धीरजहादराधीर्मदे सोमस्य मूरामूरः गर्भेण तन्नन्वेषामवेदमहम् देवानाम् च नीवानि विश्वाः शरम् महापुराय श्रीरक्षन्मधस्येनो जवसा निरदीयम् नघातमामभजोषम् च भाराभीमा सत्पक्षसा वीर्येण धीर्मापुरम् धीरजहादरादीर्मादान्नदरच्छोषुमानः अभयच्छेनो अस्मदीघदद्योर्वियज्ञदिवातभूः पुरम् धिम् सृजद्यदस्मा अवहक्षिपद्याम् मृगायुरस्तावनसा भुरण्यन् विजिप्ययीमिन्द्रावतो न भुज्यम् श्येनो च भारबृहतो अधिष्णोः अन्तःपदत्पदत्यस्य पर्णमधयामानि प्रसीदस्य नद्वेः अधश्वेतम् कलसङ्गोभिरक्तमाभिज्ञानम् मघवाः शुक्रमन्धाः अधर्यभिक्तयतम् बद्धो अग्रमिन्द्रोमदाय प्रतिभक्तिबध्यै रोमदाय प्रतिभक्तिबध्यै स्वायुगारभतत्सोपसख्यैन्द्रो अपोमनवे संस्कृतस्कः अहन्न हि वरीणाः सप्तसिन्धो न वावृणोदपि ते वक्षाणि आयुधानि शीलत्सूर्यस्येन्द्रश्चक्रम् सहसा सत्ययिन्दो अधिष्णुना बृहदा वर्तमानम् महोद्रुवो अपविश्वायुधानि अन्निन्द्रो अदहदग्निरिङ्गो प्रातस्योन्मध्यम् दीनादभीकेः दुर्गे दूरोणे कृत्वानजाता गुरुसहस्रा सर्वाणि बर्हीत् विश्वस्मात् श्रीमधमान् इन्द्रदस्योन्विशोदासीरगृणोरप्रशस्ताः अबाधेधामप्रेतम् निशत्रो रवीन्द्रधामपदिनिम् प्रधत्नैः देवा सत्यम् भगवानायुवन्तरिन्द्रश्च सोमोर्वमश्रयङ्गोः आदर्दृतमपि हितान्यस्तारिहिषसुः क्षाश्चित्तदृतानाम् आनस्तुतमुपवादेभिरुचीन्द्राणि हरिभिर्मन्दसानः विदस्तिदर्यः सवनापुरोऽन्याङ्गोषेभिर्गृणानः सत्यराधाः आहिष्मायाधिनर्यश्चिकित्वा
त्वाम् भूयमानः स्तोत्रिभिरुपयज्ञम् स्वयो अभीरुर्मन्यमानस्य श्वानेभिर्मदति सन्धवीरैः श्रावयेतस्य कर्मा वाजयज्यैरुष्टामलप्रदिशम् मन्दयज्यैः वृषानो राधसेतु विष्मान्तरम् न इन्द्रस्य तीर्थाभयम् च अच्छायोगन्तानाधमानभूति यथा विप्रम् भवमानम् गृणन्तम् आसून् सहस्राणि शतानि वज्रबाहुः सोमघवन्निन्द्रमित्राः भयम् ते श्यामसूरयो गृणन्तः भेदानासो बृहज्जीवस्य धावनेः पुरुक्षोः नगीरेन्द्रोत्तरो नद्यायाङ्गस्य वृत्तहन् नगीरेवायसात्मम् सन्ताते अनुपृष्टयो विश्वाः चक्रेवावृतुः सत्रा महाश्रुतः विश्वे जने धनात्वाः देवास इन्द्रयुधुः जलहानक्तमाधीरः यद्रोदवाधिकेभ्यश्चक्रम् कुत्साय युध्यते राजयिन्द्रसूर्यम् यत्र देवान् गृहायतो विश्वान् अयुध्यये गयित् इन्द्रवनोऽग्रहन् यत्रोदमर्त्याय कमलीनायिन्द्रसूर्यम् तापस्सचीभिरेतसम् इमादुदासी वृत्रहन्मघवन्मन्युमत्तमः अत्राहदानुमादीरः एतद्भेदुतवीर्या अमिन्द्रजगत्तमोऽंस्यम् स्त्रियम् यद्दुर्घनायुमम् वधेर्दुहितरम् दिवः दिवश्चिद्घादिहितरम् महानाहीयमाना पुरासमिन्द्रसम्पीनके अपोषा अनसस्सरः संविष्टादः विद्युषी नियत्सीम् शिश्मधदृषा एतदस्या अनस्वयेषु संविष्टम् विपास्य सारसीम् परामताः उदसिन्धम् विबाल्यम् विदस्थानामधिक्षमि अरिष्ठा इन्द्रमाययाः उपसृष्णस्य धृष्णया प्रवृक्षो अभिवेदनम् पुरो यदस्य संविनक् तथा सङ्कौलितरम् बृहदः पर्वतादधि अवाहन्निन्द्रसम्भरम् उतदासस्य वर्चिनः सहस्राणि शतावधीः अधिपञ्चप्रधीव उदत्यम् पुत्रमग्रुवः परावृत्तम् सदक्रदुः उक्थेष्विन्द्र आभजत् उदत्या दुर्गसायदूः अस्नातारासचीपतिः इन्द्रो विद्वान् अपारयत् उदत्या सत्याया सरयोरिन्द्रपारताः अर्णाः चित्ररथावधीः अमृत्वाजहितानयोन्धम् श्रोणम् च वृत्रहन्
नदत्ते सुम्नमष्टवे शतमस्मन्मयीनाम् पुरामिन्द्रो व्यास्यते दिवो दासाय दासुषे अश्वापयद्दभीताये सहस्रात्रिंशतम् हतैः दासानामिन्द्रो मायया सघेदुदासी वृत्रहान् समानयिन्द्रकोपतिः यस्ता विश्वानि चित्युषे नूनम् यदिन्द्रियम् करिष्ठायिन्द्रपौंस्यम् अज्ञानकृष्टदामीरत् भावम् वामन्त आदुरे देवो दधात्तर्यमा वामम् पूषा वामम् भगो वामम् देवः करोषति तयानश्चित्राभूवदूते सदा वृद्धः सखा तया सचष्टया वृता अस्मा सद्यो मदानाम् मह्निष्ठो वत्सरन्धरः गृहादि दारुजे वसु अभीषुणः सखीनामभिताजऋणाम् शतम् भवास्यूतिभिः अभिनाववृत्स्वचक्रन्नभर्तमर्वतः युद्भिश्चर्षणीनाम् नवदायित्वरो नामाः पदे भगच्छसि अभक्षिसूर्ये सदा संयत्त इन्द्रमन्यभस्मम् चक्राणि गधन्विरे अधत्वे अधसूर्ये तस्माहित्वा माहुरिन्मघवानम् सजीपते राधारमवीदीघयम् तस्मा सत्ययित्परीशमानाय संवते रुचिम् मंभसे वसु भीक्ष्माते सहनचलराधो वरन्त आमुराः नरच्छौत्राणि करिष्यतः अस्माकवन्तु ते शतमस्मान् सहस्रभूतयाः अस्मान् विश्वाः अभिष्टयः अस्मान् इहावृणीष्टसख्याय स्वस्तये महोराये दिविद्मते अस्मान् अभिद्धि विश्वेन्द्रराजावरीनसा अस्मान् विश्वाभिरूतिभिः अस्मभ्यम् तान् अपावृधिवृजास्ते भगोमतः अभिरिन्द्रोतिभिः अस्माकम् दृष्ट्यारथोऽद्युमाम् इन्द्राणवच्छुतः गव्यरस्मैरीयते अस्माकमुत्तमम् कृधिस्रवोः देवेषु सूर्य हर्षिष्ठम् जामीवोपरि आरूण इन्द्रवृत्रहन्नस्माकमर्धमागहि महान्महीभिरूतिभिः भ्रमिश्चिद्धासिदूतु जलाचित्रचित्रिणीष्वा चित्रम् प्रेणोश्रुतये लभ्रेभिश्चिच्छसीयाम् संहम् शिव्राधम् तमोजसा सखीभिर्ये त्वे सचाः भयमिन्द्रत्वे सचाः भयम् स्वाभिनो नुमः अस्मान् सरश्चित्ताभिरद्रिवो न भज्याभिरूतिभिः
दृष्टाभिरागहि भूयामोषत्वामतस्य खाय इन्द्रगोमदः इजो वाजाय कृष्णाये त्वं ह्येकयीसीष इन्द्रवाजस्य गोमदः नो यन्धिमहे विषम् नत्वावरन्ते अन्यथा यद्दित्सदि स्तुतो मघम् इन्द्रगिर्वणः अभित्रागोतमागिरानोषधप्रदावने इन्द्रवाजाय कृष्णाये देवोचामवीर्या आयामन्दसान आरूजः पुरोदासीरभीत्य ताते गृह्णन्ति वेधसो जानी चकर्थपौंस्या सुदेष्विन्द्रगिर्वणः हरीवृधम् तगोतमायिन्द्रत्वे स्तोमवाहसः ऐषुधा वीरवद्यसाः यच्चिद्दिशस्वतामसीन्द्रसाधारणस्त्वम् नम्रावयङ्गावामहे अर्वाचीनो वसो भवास्मे सुमत्स्वान्धतः सोमानामिन्द्रसोमपाः अस्माकम् कामतीनामा सोम इन्द्रयच्छतु अर्वागावत्तया हरी रोरासम् च नोघसो जोषयाः सेगिरश्च नः दूयुरीवयोषणाम् सहस्रम् विधीनाम् युक्तानामिन्द्रामीमहे शतम् रावस्य कार्याः सहस्राते सदा भयङ्गभामाच्छापयामसि अस्मत्काराधयेतु ते दशते कलसानाम् हिरण्यानामधीमहि भूरिदासि वृत्तहन् भूरिदा भूरिदेहि नो मादभ्रम् भूर्याभर भूरिहेजिन्द्रवित्ससि भूरिदाह्यसि श्रुतः पूरुत्तासूरवृत्तहन् आनो भजस्वनाथसि ते बभ्रो विचक्रसंसामि घोषणो न पात् माभ्याङ्गा अनुशिश्रदः अनीनकेव विद्रधेन वे द्रुपदे अद्भरे बभ्रूयामेषु शोभेते अहम्मवुस्रयाम्ये रमनुस्रयाम्ये बभ्रूयामेष्वश्रुधा भद्रम् नो अपि वातयमनाः हरिः सर्वबुद्धो दूतमिव वाचमिष्य उपस्थिरे स्वैतरीम् धेनुमीले देवास्तरणिभिरेभैः परिज्ञाम् सद्यो अपसो बभूवुः यदारमक्रम् गृभवः पितृभ्याम् परिविष्टिवेषणादंसनाभिः आदिदेवानामुपसख्यमाजम् धीरासः पुष्टिमवहन्मनायै नर्ये दत्तः पितरायुवानासनायुपे
वजरणासयाना देवाजो विद्वान् ऋभुरिङ्गवन्तो मधुत्सरसो नो वन्तु यज्ञम् यत्संवत्स मृभवो गामरक्षन् यत्संवत्स मृभवो मा अभिंसन् यत्संवत्समभरन् वासो अस्यास्ताभिः समीभिरमृतत्वमासुः ज्येष्ठाः तमसाद्वागणेति गणीयान्त्रेण भामेत्याह निष्ठाः चतुरस्करे तिष्ठष्टानुभवस्तत्तान यद्वचो वः सत्यमो दुर्नरयेमाहि चक्रुरनुस्वधा मृभवो जग्मुवेताम् राजमानाम् समसाम् अहेवावेन त्वष्टाः चतुरो ददृष्टान् बाधसद्योन्यदगोह्यस्यादिच्छेरणम् प्रभवः ससङ्काः सुक्षेत्रा गृह्मन्ननायन्त सिन्धोन्ध्वन्वा तिष्ठन्नोषधीर्निम्नमापाः रथम् ये चक्रुः सुवृतम् गधेष्ठाम् ये धेनुम् विश्वयुवम् विश्वरूपाम् नरालक्षन् मृभवो रयिन्नस्वरसस्वरसस्वहस्ताः अभोत्येषामजूरङ्गदेवाभिकृत्वामनसागीध्यानाः वायो देवानाम् प्रभवत्सुतमेऽङ्गस्तर्भुक्षावरुणस्य विद्वाः ये हरिवेदयोक्तामदम् इन्द्राय चक्रस्वयुजाये अस्वाः हे राजस्फोटम् द्रवीणान्यस्मे धत्तविभवः क्षेमयन्तो न मित्रम् इदान्नः कीर्तिमुदवो मदम् धर्मऋते श्रान्तस्य सख्याय देवाः तेनो नमस्मे ऋभवो वसूनि तृतीय अस्मिन् सर्वाणे दधाता ऋभर्निर्भावाजयिन्तो नो अच्छेमयज्ञम् रत्नधेयो राजात जाह्यो धिषणादेव्यन्नामधात्मीतिम् संवदा आत्मदावः जारासो जन्मनो वाजरत्नामुदर्दुभिर्भवो मादयध्वम् तम् भोमधा आत्मदसम् परम् धिस्सुवीरामस्मे रजिमे राजध्वम् अयम् वो यज्ञविर्भवो कार्यमामनुष्मत्प्रतिवो दधिद्वे प्रोच्छाजुजुषाणासो अस्तुरभूतविश्वेः अग्र्योतवाजाः अभूतवो विधेरत्नदेयमितानो रासुषेमत्याय इदरदाचार्भवो ददेवो महि तृतीयम् सवनम् वदाय आवाजायातोपनर्भुक्षमो नरोद्रवीणसो गृहाणाः आवक्तीतयोभिभित्ते अह्नामिमाहस्तम् नभस्वायिवग्मन् आनवादस्ववसो यातनोपेमुम् यज्ञम् नमसाहूयमानाः सजोषससूरयो यस्य कस्तमध्वः पादरत्नधा इन्द्रामन्तः
सजोषायिन्द्रवरुणेन सोमम् सजोषाः पाहि गिर्वणो मरुद्भिः अग्रेवाभिर्ऋतुपाभिः सजोषाज्ञास्पत्नीभिरत्नदाभिः सजोषाः सजोषसाहित्यैर्मादयध्वम् सजोषसर्वभः पर्वतेभिः सजोषसो दैव्येन सवित्रा सजोषसः सिन्धुभिरत्नदेभिः ये अश्विनाये विगराजभूति एवं तदक्षर्भवो ये अश्वा ये अम्सत्राजर्धग्नोदशीले विद्भो नरस्वपत्यानि चक्रुः ये गोमन्तम् वाजमन्तम् सुवीरम् रयम् धत्तवसुमन्तम् पुरुक्षम् ये अग्रे पार्भवो मन्तसानास्मे धत्तये च रातिम् गृह्णन्ति आभाभूतनमोदीदृढामानिः स्वस्तार्भवो यज्ञे अस्मिन् समिन्द्रेण मदधसमरुद्भिः सम्राजभिरत्नधेयाय देवाः అమ్మ దయ ఉంటే అన్నీ ఉన్నట్టే. శ్రీ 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 లలితా త్రిపుర సుందరి పీఠం సింహాచలం.